ஸ்ரீ குருபியோன மக அனைவருக்கும் நமஸ்காரம் இன்று கிருத்திகை நேரில் வரவழைக்கும் ஒரு அதி அற்புதமான ஸ்ரீ சுப்பிரமணிய மந்திரம் பார்க்கலாம் இந்த மந்திரம் ஹயக்ரீவரால் எப்பேற்பட்ட தீராத பிரச்சனையானாலும் தீராத நோயாக இருந்தாலும் இந்த மந்திரத்தை ஒரே ஒரு முறை கேட்டாலும் சொன்னாலுமே முருகப்பெருமானி நேரில் வந்து அந்த கஷ்டத்தை தீர்த்து வைப்பார் என ஹயகிரீவரால் சொல்லப்பட்டது இந்த ஸ்ரீ சுப்ரமணிய மாலா மந்திரத்தை தினமுமே படித்து வந்தால் தீமைகள் அகலும் அனைத்தும் வசப்படும் நோய்கள் அகலும் பயம் விலகும் முருகப்பெருமானையே நேரில் வா என அழைப்பது போல் பொருள் தருவதாக இந்த மந்திரம் அமைக்கப்பட்டுள்ளது இந்த மந்திரம் முருகப்பெருமானை மட்டுமின்றி விநாயகர் சிவன் ஹைக்ரீவர் குபேரர் என அனைத்து தெய்வங்களையும் போற்றுவதாக அமைக்கப்பட்டுள்ளது இந்த நன்னாளில் அவசியம் இந்த மந்திரத்தை ஒருமுறை சொல்வதால் தீராத வியாதிகள் துன்பங்கள் விலகிடும் தெரிந்து கொள்ளலாம் ஸ்ரீ சுப்பிரமணிய பிரசன்ன மாலா மந்திரம் ஓம் ஸ்ரீ கணேசாய நமக ஓம் ஸ்ரீ குருவே நமக ஓம் அஸ்ய ஸ்ரீ சுப்பிரமணிய பிரசன்ன மாலா மந்திரம் ॐ नमो भगवते रुद्रकुमाराय षडाननाय शक्तिहस्ताय अष्टादशलोचनाय शिखामणिप्रलङ्कृताय क्रौञ्चगिरिमर्दनाय तारकासुरमारणाय ॐ श्रीं ऐं क्लीं ह्रीं हूं पट् नमः ॐ नमो भगवते गौरीसुताय अघोररूपाय उग्ररूपाय आकाशस्वरूपाय शरवणभवाय शक्तिशूलगदापरशुहस्ताय पाशाङ्कुशतोमरबाणमुसलधराय अनेकशस्त्रालङ्कृताय ॐ श्रीसुब्रह्मण्याय हारणूपुरकेयूरकनकुण्डलमेकलात्यनेकसर्वाभरणालङ्कृताय सदानन्दशरीराय सकलरुद्रगणसेविताय सर्वलोकवशङ्कराय सकलभूतगणसेविताय ॐ रं नं लं स्कन्दरूपाय सकलमन्त्रगणसेविताय गङ्गापुत्राय भूतप्रेतपिशाचगणसेविताय असुरकुलनाशनाय ॐ श्रीं ऐं क्लीं ह्रीं हूं पट् नमः ओम नमो भगवते तेजोपा भूतग्रह प्रेतग्रह पिशाचग्रह यक्षग्रह राक्षसग्रह वेतालग्रह भैरवग्रह असुरग्रह आकर्षय आकर्षय बन्दय बन्दय सन्त्रासय सन्त्रासय आर्पाटय आर्पाटय चेदय चेदय शोषय शोषय बलेन प्रहारय प्रहारय सर्वग्रहान्मारय मारय ॐ श्रीं क्लीं ह्रीं परमन्त्र परतन्त्र परयन्त्र परविद्याबन्धनाय आत्ममन्त्र आत्मतन्त्र आत्मविद्याप्रकटनाय परविद्याछेदनाय आत्मविद्यास्थापनाय ॐ श्रीं क्लीं ह्रीं हूं पट् नमः ॐ नमो भगवते महाबलपराक्रमाय मां रक्ष रक्ष ॐ आवेशय आवेशय ॐ शरवणभवाय ॐ श्रीं क्लीं सौः ऐं सर्वग्रहान् मम वशीकरण कुरु कुरु सर्वग्रहं चिन्दि चिन्दि सर्वग्रहं मोहय मोहय आकर्षय आकर्षय आवेशय आवेशय उच्चाटय उच्चाटय सर्वग्रहान् मम वशीकरण कुरु कुरु ॐ सौः रं लं एकाह्निक द्वयाह्निक त्रयाह्निक चातुर्थिक पञ्चमज्वर षष्टमज्वर सप्तमज्वर अष्टमज्वर नवमज्वर महाविषमज्वर सन्निपादज्वर ब्रह्मज्वर विष्णुज्वर यक्षज्वर सकलज्वर हतं कुरु कुरु समस्तज्वरम् उच्चाटय उच्चाटय भेदेन प्रहारय प्रहारय ॐ श्रीं क्लीं ह्रीं हूं पट् नमः ॐ नमो भगवते द्वादशभुजाय तक्षकानन्दकार्कोटकसङ्गमहासङ्ग पद्ममहापद्मवासुकी गुलिकमहागुलिकादीन् समस्तविषं नाशय उच्चाटय उच्चाटय राजवश्यं भूतवश्यम् अस्त्रवश्यं पुरुषवश्यं मृगसर्पवश्यं सर्ववशीकरण कुरु कुरु मां रक्ष रक्ष ॐ शरवण भव ॐ श्रीं क्लीं वशीकरण कुरु कुरु ॐ शरवण ॐ ऐं आकर्षय आकर्षय ॐ शरवण ॐ स्तम्भय स्तम्भय ॐ शरवण ॐ सम्मोहय सम्मोहय ॐ शरवण ॐ रं मारय मारय ॐ शरवण भव ॐ ऐं लं उच्चाटय उच्चाटय ॐ शरवण भव ॐ श्रीं विद्वेषय विद्वेषय वात पित्तश्लेष्मादिव्याधीन्नाशय नाशय सर्वशत्रून् हन हन सर्वदुष्टान् सन्त्रासय सन्त्रासय मम साधून् पालय पालय मां रक्ष रक्ष अग्निमुखं जलमुखं बाणमुखं सिंहमुखं व्याघ्रमुखं सर्पमुखं सेनामुखं स्तम्भय स्तम्भय बन्दय बन्दय शोषय शोषय मोहय मोहय श्रीं बलं चेदय चेदय बन्दय बन्दय जपेन प्रहारय प्रहारय ॐ श्रीं क्लीं ह्रीं हूं हूं पट् नमः ॐ नमो भगवते महाबलपराक्रमाय कालभैरव कपालभैरव क्रोधभैरव उद्दण्डभैरव मार्ताण्डभैरव संहारभैरव समस्तभैरवान् उच्चाटय उच्चाटय बन्दय बन्दय जपेन प्रहारय प्रहारय ॐ श्रीं त्रोटय त्रोटय ॐ नं दीपय दीपय ॐ ईं सन्ता श्रीं उन्मत्तय उन्मत्तय ॐ श्रीं ह्रीं क्लीं ऐं ईं लं सौः पाशुपतास्त्र नारायणास्त्र सुब्रह्मण्यास्त्र इन्द्रास्त्र आग्नेस्त्र ब्र्मास्त्र यमस्त्र वारुणास्त्र वायुव्यास्त्र कुबेरास्त्र ईशानस्त्र अंधकारास्त्र गवास्त्र असुरास्त्र गुड़ास्त्र सर्पास्त्र पर्वतास्त्र अश्वास्त्र गजास्त्र सिंहास्त्र मोहनास्त्र भैरवास्त्र मयास्त्र नाशय भक्षय भक्षय बक उच्चाट उच्चाटय ॐ श्रीं क्लीं ह्रीं छिद्ररोग श्वेतरोग कुष्ठरोग अपस्माररोग भक्षरोग बहुमूत्ररोग प्रेमेघग्रन्थिरोग महोदर रक्तक्षय सर्वरोग श्वेतकुष्ठपाण्डुरोग अतिसर्वरोग मूत्रकृत्स्न गुल्मरोग सर्वरोगान् हन हन उच्चाटय उच्चाटय सर्वरोगान्नाशय नाशय ॐ लं सौः हूं पट् नमः मक्षिका मशका मद्गगुषपिपीलिका मूषिका मार्जालाश्येन कृत्र वायसदुष्टपक्षि दोषान्नाशयनाशय दुष्टजन्तोन्नाशयनाशय ॐ श्रीं ऐं क्लीं ह्रीं ईं नं लौं सौः शरवणभवहूं पट् नमः इति श्रीमत्कुमारतन्त्रे हैग्रीवागस्त्यसंवादे शतमिति पटलम् नाम ॐ श्रीसुब्रह्मण्यप्रसन्नमालामन्त्रम् सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः